श्रीमात्रे नमः ॐ मातङ्ग्यै नमः ॐ विजयायै नमः ॐ श्यामायै नमः ॐ सचिवेस्यै नमः ॐ सुखप्रियायै नमः ॐ नीपप्रियायै नमः ॐ कदम्बेस्यै नमः ॐ मदघूर्णितलोचनायै नमः ॐ भक्तानुरक्तायै नमः ॐ मन्त्रेस्यै नमः ॐ पुष्पिण्यै नमः ॐ मन्त्रिण्यै नमः ॐ शिवायै नमः ॐ कलावत्यै नमः रक्तवस्त्रायै नमः ॐ अभिरामायै नमः ॐ सुमध्यमायै नमः ॐ त्रिकोणममध्यनिलयायै नमः ॐ चारुचन्द्रावतंसिन्यै नमः ॐ रहःपूज्यायै नमः ॐ केलये नमः ॐ योनिरूपायै नमः ॐ महेश्वर्यै नमः ॐ भगप्रियायै नमः ॐ भगाराध्यायै नमः ॐ सुभगायै नमः ॐ भगमालिन्यै नमः ॐ रतिप्रियायै नमः ॐ चतुर्बाहवे नमः ॐ सुवेण्यै नमः ॐ चारुहासिन्यै नमः ॐ मधुप्रियायै नमः ॐ श्रीजनन्यै नमः ॐ सर्वाण्यै नमः ॐ शिवात्मिकायै नमः राज्यलक्ष्मीप्रदायै नमः ॐ नित्यायै नमः ॐ नीपोद्याननिवासिन्यै नमः ॐ वीणावत्यै नमः ॐ कम्बुकण्ठ्यै नमः ॐ कामेस्यै नमः ॐ यज्ञरूपिण्यै नमः ॐ सङ्गीतरसिकायै नमः ॐ नादप्रियायै नमः ॐ नीलोत्पलद्युतये नमः ॐ मतङ्गतनयायै नमः ॐ लक्ष्म्यै नमः ॐ व्यापिन्यै नमः ॐ सर्वरंजिन्यै नमः ॐ दिव्यचन्दनदिग्धाङ्ग्यै नमः ॐ यावकार्द्रपदाम्बुजाय नमः ॐ कस्तूरीतिलकायै नमः ॐ सुब्रुवे नमः ॐ बिम्बोष्ट्यै नमः ॐ मदालसायै नमः विद्याराज्ञ्यै नमः ॐ भगवत्यै नमः ॐ सुधापानानुमोदिन्यै नमः ॐ शङ्खताडङ्किन्यै नमः ॐ गुह्यायै नमः ॐ योषित्पुरुषमोहिन्यै नमः ङ्करीभूतगीर्वाण्यै नमः ॐ कौलिन्यै नमः ॐ अक्षररूपिण्यै नमः ॐ विद्युत्कपोलफलिकायै नमः ॐ मुक्तारत्नविभूषितायै नमः ॐ सुनासायै नमः ॐ मध्याय नमः ॐ श्रीविद्यायै नमः ॐ भुवनेश्वर्यै नमः ॐ पृधुस्तन्यै नमः ॐ ब्रह्मविद्यायै नमः ॐ सुधासागरवासिन्यै नमः ॐ गुह्यविद्यायै नमः ्याङ्ग्यै नमः ॐ यन्त्रिण्यै नमः ॐ रतिलोलुपायै नमः ॐ त्रैलोक्यसुन्दर्यै नमः ॐ रम्यायै नमः ॐ स्रग्िण्यै नमः ॐ कीरधारिण्यै नमः ॐ आत्मैक्यसुमुखीभूतजगदाह्लादकारिण्यै नमः ॐ कल्पातीतायै नमः ॐ कुण्डलिन्यै नमः ॐ कलाधारायै नमः ॐ मनस्विन्यै नमः ॐ अचिनन्तविभवायै नमः ॐ रत्नसिंहासनेश्वर्यै नमः ॐ पद्मासनायै नमः ॐ कामकलायै नमः ॐ स्वयंभूकुसुमप्रियायै नमः ॐ कल्याण्यै नमः ॐ नित्यपुष्पायै नमः ॐ साम्भवीवरदायिन्यै नमः ॐ सर्वविद्याप्रदायै नमः ॐ वाच्यायै नमः ॐ गुह्योपनिषदुत्तमायै नमः ॐ कर्यै नमः ॐ भोक्त्र्यै नमः ॐ जगत्प्रत्यक्षसाक्षिण्यै नमः ॐ ब्रह्मविष्णुसजनन्यै नमः ॐ सर्वसौभाग्यदायिन्यै नमः ॐ गुह्यातिगुह्यगोप्त्र्यै नमः ॐ नित्यक्लिन्नायै नमः ॐ अमृतोद्भवायै नमः कैवल्यधात्र्यै नमः ॐ वसिन्यै नमः ॐ सर्वसम्पत्प्रदायिन्यै नमः इति श्रीश्यामलाष्टोत्तरशतनामावळिः